जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। सर्गः 14 श्लोक नंबर 1। अथ चतुर्दशः सर्गः। समुहूर्तमिव ध्यात्वा मनसा चाधिगम्यताम् अवक्तुतो महातेजा प्राकारं तस्य वेश्मनः। स तु संहृष्टसर्वाङ्गः प्राकारस्थो महाकपिः पुष्पिताग्रान् वसन्तादौ ददर्श विविधान् द्रुमान्। सालानशोकान् भव्यांश्च चम्पकांश्च सुपुष्पितान् उद्दालकान् नागवृक्षांश्चूतान् कपिमुखानपि तथाम्रवणसम्पन्नान् लताशतसमन्वितान् जामुक्त इव नाराचः पुप्तुवे वृक्षवाटिकाम्। सप्रविश्य विचित्रां तां विहगैरभिनादितां राजतैः काञ्चनैश्चैव पादपैः सर्वतो वृतां विहगैर्मृगसङ्घैश्च विचित्रां चित्रकाननाम् उदितादित्यसङ्काशां ददर्श हनुमान् बली। वृतां नानाविधैर्वृक्षैः पुष्पोपगफलोपगैः कोकिलैर्भृङ्गराजैश्च मत्तैर्नित्यनिषेविताम् प्रहृष्टमनुजां काले मृगपक्षिमदाकुलां मत्तबर्हिणसङ्घुष्टां नानाद्विजगणायुतां मार्गमाणो वरारोहां राजपुत्रीमनिन्दितां सुखप्रसुप्तान् विहगान् बोधयामास वानरः। उत्पतद्भिर्द्विजगणैः पक्षैर्वातैः समाहताः अनेकवर्णा विविधा मुमुचुः पुष्पवृष्टयः। पुष्पावकीर्णशुशुभे हनूमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः। दिशः सर्वाभिधावन्तं वृक्षखण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मेनिरे। वृक्षेभ्यः पतितैः पुष्पैरवतीर्णः पृथग्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता। तरस्विना ते तरवस्तरसा बहुकम्पिताः कुसुमानि विचित्राणि ससृजुः कपिना तदा। निर्धूतपत्रशिखराशीर्णपुष्पफलद्रुमाः निक्षिप्तवस्त्राभरणा धूर्ता इव पराजिताः हनूमता वेगवता कम्पितास्तेन गौतमाः पुष्पपत्रफलान् याशु मुमुचुः फलशालिनः। विहङ्गसङ्घैर्हीनास्ते स्कन्धमात्राश्रया द्रुमाः बभूवुरगमाः सर्वे मारुतेन विनिर्धुताः। विधूतकेशी युवतिर्यथा मृदितवर्णका निपीतशुभदन्तोष्ठी नखैर्दन्तैश्च विक्षता तथा लाङ्गूलहस्तैस्तु चरणाभ्यां च मर्दिता तथैवाशोकवनिका प्रभग्नवनपादपा। महालतानां दामानि व्यधमत्तरसा कपिः यथा प्रावृषिवेगेन मेघजालानि मारुतः। जानकीकान्तस्मरणं जय जय राम राम।